निर्धूतासे च कल्मषम् रामः सुग्रीवमालोक्य सस्मितं वाक्यमब्रवीत्। मायामोहकरीं तस्मिन् वितन्वन् कार्यसिद्धये सखे त्वदुक्तं यत्तन्मां सत्यमेव न संशयः। किन्तु लोका वदिष्यन्ति मामेव रघुनन्दन कृतवान् किं कपीन्द्राय सख्यं कृत्वाग्निसाक्षिकम्। इति लोकापवादो मे भविष्यति न संशयः। ससमादाद्वय्य भद्रं ते गत्वा युद्धाय वालिनम्। बाणेनैकेन तं हत्वा राज्ये त्वामभिषेचये तथेति गत्वा सुग्रीवः किष्किन्धोपवनं द्रुतम्। कृत्वा शब्दं महानादं तमाह्वयत वालिनं तच्छ्रुत्वा भ्रातृनिनदं रोषताम्रविलोचनः। निर्जगाम गृहान् शीघ्रं सुग्रीवो यत्र वानरः तमापतन्तं सुग्रीवः शीघ्रं भक्षस्त्वताडयत्। सुग्रीव